मन्दस्मितशतकं श्लोकास् 81 to 90। अश्रान्तं परतन्त्रितः पशुपतिः त्वल्बलदहासाङ्कुरैः श्रीकामाक्षितदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दलतिप्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लती। किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नव पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं स्वित्वन्निकटं गिरो मधुरिमा अभ्यासाय गव्यं पयः। श्रीकाञ्चीपुरनायक प्रियतमे मन्दस्मितं तावकम्। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवीविभ्रमसन्तते पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रिय शशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्ते सूक्तिझरीरसस्य लहरी कारुण्यपातो निधेः। वाटी काचन कौसुमी मधुरिमा स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचोः नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम्। उत्तुङ्गस्तनमण्डलस्य विलस लावण्यलीला नटी रङ्गस्य स्फुटमूर्ध्वसी मणिमुहुः प्राकाश्यमभ्येयुषी। श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्याङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम्। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं शम्भो किं पुनरञ्जितस्मितरुचः पाण्डित्यपात्रीकृतम्। अम्भोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते। पुंभिर्निर्मलमानसैर्विदधते मैत्रीं दृढं निर्मलां कर्तुं कर्मलयं च निर्मलतमां
कीर्तिं लभन्तेतरां सूक्तिं पक्ष्मलयन्ति निर्मलगुणा यत्तावका सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयेन इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्थिमुच्चाटयन् हिंसन् संस्मृतिडं परं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टता।